वयं स यस्य शर्मन्नवोभिरग्नेरेधते ज्येष्ठेभिर्यो भाजभिर्षूणां पर्येति परिवीतो विभावा यो भानुभिर्विभावाः विभात्यग्निर्देवेभिर्वृतावाजस्रः आयो विवाय सख्या सखिभ्योपरिकृतो अत्यो न सप्तिः ईशेयो विश्वस्य देववीतेरीशे विश्वायुर्योऽष्टौ आयस्मिन् मनाहवीं षड्नावरिष्टरथस्कभ्नादिसूषैः सूषेभिर्वृतो जुषाणो अर्कैर्देवाङ्गच्छारघुपत्वाजिगाति आयिष्ठसंविष्टो अग्निराजीगस्ति देवान् नभुस्रामिन्द्रं नरेजमानमग्निं येभ्यर्नमो विराकृणुध्वम् आयं विप्रासो मतिभिर्गृह्णन्ति जातवेदसं जुह्वं सहाराम् यस्मिन् विश्वावसो नियग्मुर्वाजेनास्वास्सप्ती वन्दयेवैः अस्मे भूतीन्द्रवाततमार्वादीना अग्नाग्रेणुष्व अधाह्यग्ने मुह्नानि सद्या सद्यो जज्ञानो हव्यो बभूथ देवासो अनुकेतमायन्नधावर्धन्त प्रथमासभूमाः स्वस्ति नो दिवो अग्ने पृथिव्या विश्वायद्धेहि यजथाय देव सदेमहितवदस्मप्रकेतैरोरुष्यान गुरुभिर्देव संश्रीः इमाग्ने मतयस्तुभ्यं जाता गोभिरस्वैरभिक्रीडन्ति राधाः यदा देवत्तो अनुभोगमानड्वसो दधानो मतिभिः सुजाता अग्निं मन्ये पितरमग्निमापिमग्निं भ्रातरं सदमित्सखायम् अग्नेरनीकं बृहतस्वर्यं दिवि शुक्रं यजतं सूर्यस्य सिद्धा अग्ने धियो अस्मे सनुद्धीर्यन्त्राय सेदमानित्य होता वासरोहितस्वपुरक्षुद्युभिरस्माभिर्वाममस्तु विभिर्हितं मित्रमेव प्रयोगं रत्नमृत्विजमध्वरस्य जारम् बाहुभ्यामग्निमायभोजनन्त विक्षुहोतारम्यसादयन्त स्वयं यजस्वदिविदेव देवान् किन्ते पाकः कृणवदप्रचेताः यथाय ऋतुभिर्देव देवानेवाय यजस्वतन्वं सुजात भवानो अग्ने वितोत गोपा भवा भजस्कृतनो वयोधाः आस्वाजनः सुमहो हव्यदातिन्द्रास्वोदनस्तन्वो अप्रायुच्छन् बृहताजात्यग्निरारोदसी वृषभोरोरवीति इवस्तिदन्तामुपमामुदानलपामुपस्थे महिषो वाबद्धा मोदगर्भो वृषभः प्रगुप्मानस्रेमावत्सशिमीमां परावीत्। स स देवताद्युध्यतानि कृण्वन् स्वेषु क्षयेषु प्रथमो जिगाति। आयो मूर्धानं वित्रोरलभ्यन्यध्वरेदधिरे शूरो अर्णाः। अस्य पद्मन्नरुषीरस्वबुध्नारुतस्य योनौ धन्वो जुषन्त। उषोषो हिवासो अग्रमे ऋत्वं यमयोरभवो विभावा। ऋताय सप्तदधिषे पदानि जनयन् मित्रं तन्वे स्वायै। भुवश्चक्षुर्महर्तस्य गोपा भुवो वरुणाय ऋताय वेषि। भुवो अपान्नपाज्जातवेदो भुवो दूतो यस्य हव्यं विजोषः। भुवो यज्ञस्य रजसश्च नेता यत्रा नियत्यस्य च से शिवाभिः। दिवि मूर्धानं दधिषे स्वर्षां जिह्वामग्ने चकृषे हव्यवाहम्। अस्य कृतक्रतूनामव्रे अन्तरिच्छन् गीतिं पितुरेवैः परस्य। सदस्यमानः पित्रोरुपस्थे जामिर्ब्रुवाण आयुधानि वेति। पवित्र्याण्यायुधानि विद्वानिन्द्रेषित आख्यो अभ्ययुध्यते। जीर्णानं सप्तरश्मिं जघन्वान् बाष्पस्य चिन्निःसृजेरोगाः। भूयेनिन्द्र उदिनक्षं तमोजो वाभिनत्सत्त्वधर्मण्यमानम्। बाष्पस्य चिद्विश्वरूपस्य गोनामाचक्राणस्त्रीणि शीर्षापरावर्ग। आहोहिष्ठामयो भुवस्तानभूत्येतधातन महेरणाय चक्षसे। यो वः शिवतमो रसस्तस्य भाजयते हनाः। सतीरीव मातराः। तस्मारङ्गमामभोजस्य क्षयाय जिन्वथ। आवो जनयथा जनः। शन्नो देवीरभिष्टय आपो भवन्तु बीतये। संयोरभिश्रवन्तु नः। ईशानावार्याणां क्षयन्तीश्चर्षणीनाम्। अपोयाजामि भेषजम्। अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा। अग्निं च विश्वसम्भुवम्। आपप्रणीतभेषजं वरोधं तन्वे ये मम योक्तसूर्यं दृशे। इदमापप्रवहत यत्किञ्च दुरितं मयि। यद्वाहमभिदुद्रोह यद्वा शेपभूतानृतम्। आपो अद्यान्वाचारिषं रसेन समागस्महि। अयस्त्वानग्नागहितं मासं सेजवर्चसा। ससृषीस्तदपसोऽधिभानक्तं च ससृषीः। वरेण्यक्रतोरहमा देवीरवसे हुवे। ओजित्सखायं सख्याववृत्यां गिरः पुरोचिरन्नमं जगन्वान्। युजन्नपातमादधीतभेदाधिक्षमिप्रतरं दीध्यानः। न ते सखा सख्यं वष्ट्येतत्सलक्ष्मा यद्विषुरूपा भवाति। महस्पुत्रासो असुरस्य वीरा दिवो धर्तारमुर्विया परिख्यन् सन्ति घाते अमृतास एतदेकस्य नित्यजसंवर्त्यस्य मनो मनसि धाय्यस्मे जन्मः पतिस्तन्वा अमावीविश्याः न यत्पुरा च गृमागद्धनूनमृता वदन्तो अनृतं रपेम गन्धर्वो अप्सुर्या च योषा सा नो नाभिः परमं चामितं नौ गर्भेणुनौ जनिता दम्पती गर्देवस्तुष्टा सविता विश्वरूपः वीरस्य प्रवीरस्य व्रता निवेदनाभस्य पृथिवी उतद्यौः को अस्य वेद प्रथमस्यान्नः कयीन्द्रदर्शकैः प्रवोचत् बृहन्मित्रस्य वरुणस्य धाम तदुग्रव आहनो वीच्यामृण यमस्य मायम्या अङ्कामागन् समाने योनौ सहसेय्याय जायेव पत्ये तन्नं विविच्यां विचिद्गृहे वरत्येव चक्रा न तिष्ठन्ति न निमिषन्ते ते देवानां स्वसजिह ये चरन्ति अन्येन मदाहनो याहि पूजं तेन विगृहरथ्येव चक्रा रात्रीभिरस्माभिर्दशस्येत् चक्षुर्मुहुरन्मीयात् युगामेधिव्यामिषुनासबन्धूर्यमस्य विव्रियादजामि आघाता गच्छानुत्तरायुगानि यत्र जामयः कृणवन्नजामि उपवर्गृहिवृषभाय बाहुमन्यमिच्छस्व सुभगे पतिं मत् किं भ्राता सद्यजनाथं भवादिगिमस्वसायन्निर्वेदन्निगच्छात् काममूता भक्ते एतद्रवामि तन्वा मे तन्वा हंसं विवृद्धि नवामूते तन्वा तन्वा हंसं पृच्छां पापमाहुर्यस्वसारं निगच्छात् अन्येन प्रमुदः कल्पयस्व न ते भ्राता सुभगे मह्येतत् गतो वदासि यमनैव ते मनो हृदयं चाविदाम अन्या किल त्वां कक्ष्येव युक्तं परिष्वजाते पूजेव वृक्षम् अन्यमूढत्वं यं यन्यमुत्वां परिष्वजाते पूजेव वृक्षम् तस्य वात्वं मन इच्छा स वातमाधा गणष्वसंविदं सुभद्राम् वृषावृष्टे दुर्हेतोहसा दिवः पयां दिवः को अदिदेवताभ्यः विश्वं दरेदवरुणो यथा धिया स यज्ञियो यजतु यज्ञियां ऋतून् प्रपद्गन्धर्वीरप्याजयोषणानदस्य नादे परिपातु मे मनः इष्टस्य मध्ये अधिनिधातु नो भ्राता नो ज्येष्ठः प्रथमो विमोचति स्वचिन्नु भद्राक्षुमदीयसस्वत्कुषामुवासमनभे स्वर्वती। यदीमुसन्तमुसतामनुक्रतुमग्निं होतारं विदधाय ईजानन् अधत्यन्द्रप्सं विभ्वं विलक्षणं विराभरदिषितस्येनो अध्वरे। यदि विशो वृणते दस्ममार्या अग्निं होतारमधीरजायत। सदाशिरण्वो यवसेव पुष्यते होत्राभिरग्ने मनुषस्वध्वरः। विप्रस्य वायच्छ समानमुख्यां ससवामुपयासि भूरिभिः। वीरय पितराजाराभगमयक्षति हर्यतो हृत्तयिष्यति। विभक्तिवह्निः स्वपस्यते मखस्तविष्यते असुरो वेपते मती। यस्ते अग्ने सुमतिं मत्तो अक्षः सहसः अधिसप्रसृण्वे। इषं दधानो वरमानो अस्यैरासद्युमान् भूषति द्यून्। यदग्नयेषा समीतिर्भवाति देवी देवेषु यजता यजत्र। रत्ना च यद्विभजासि स्वधामो भागं नो अत्र वसुमन्तं वीतात्। श्रुधीनो अग्ने सदने सधस्थे युक्ष्वारसमृतस्य द्रवित्वम्। आनो वहरोदसी देवपुत्रे माकिर्देवानामुपभूरिहस्याः। यावाहक्षामा प्रथमे ऋतेनाभिस्रावे भवतः सत्यवाचा। एवो यन्मत्तान्यजथाय कृण्वन् सीदद्धोता प्रत्यं स्वमसंयन्। देवो देवान् परिभोर्ऋतेन वहानो हव्यं प्रथमश्चीकित्वान्। धूमकेतुः समिधा भार्जीको मन्त्रो होता नित्यो वाचायजीयान्। स्वादेवस्यामृतं यदि गोरतो जातासो धारयन्त उर्वी। विश्वे देवानुदत्ते यजुर्गुर्दुहे यदेनी दिव्यं घृतं वाः। अर्चामि वां वर्धायापो घृतस्नोद्या भूमि शृणुतं रोदसी मे। अहायद्यावोऽसु नीतिमजन्मध्वानो अत्र पितराशिषीताम्। किं स्विन्नो राजा जगृहे कदस्यादिव्रतं च कृमाको विवेद। मित्रश्चिद्धिष्माजुहुराणो देवान् श्लोको न जातामभिवाजो अस्ति। दुर्मन्वत्रामृतस्य नाम सरक्ष्मा यद्विषुरूपा भवाति। यमस्य यो मनवाते सुमन्त्वग्नेतमृष्वभाष्यप्रयुच्छन्। यस्मिन् देवा विदधे मादयन्ते विवस्वतः धारयन्ते। सूर्ये ज्योतिरदधुर्मास्याक्तोन्परिज्योतनिं चलतो अजस्रा। यस्मिन् देवामन्नानि सञ्चरन् जवीच्ये येन वयमस्य विद्म। मित्रो नो अत्रादितिरणागान् सविता देवो वरुणाय वोचते। विद्धि नो अग्ने सदने सधस्थे युक्ष्वा रथममृतस्य द्रवित्नुम्। आ नो वह रोदसी देवपुत्रे मा यद्देवानामपभूरिकस्याः। देवान् ब्रह्म पूर्व्यम् नमोभिर्विश्लोकयेतु पथ्येव सूरेः। शृण्वन्तु विश्वे अमृतस्य पुत्रा ये धामानि दिव्यानि तस्थुः। इमे यतमाने यदैतं प्रवाम्भरन्मानुषा देवयन्ताः। आसीदतं स्वमु लोकं विदाने स्वादस्ते भवतमिन्दवेनः। पञ्चपदानि रूपो अन्वरोहं चतुष्पदीमन्वे बिभ्रतेन। अक्षरेण प्रतिविमयेतामृतस्य भावधि सम्पूनामि। देवेभ्यः कमवृणीतमृत्युं प्रजायैकममृतं नावृणीत। बृहस्पतिं यज्ञमाकृण्वदर्षिं प्रियां यमस्तन्वाकारीरेषीत्। सप्तक्षरं दिशितवे मरुत्वदे पित्रे पुत्रासो अप्यवीवतं कृतम्। उभेयतस्योभयस्य राजत उभेयते ते उभयस्य पुष्यतः। उभेयवांसं प्रवतो महीरणो बहुभ्यः पन्थामनवस्पसानम्। वैवस्वतं सङ्गमनं जनानां यमं राजानं हविषादुवस्य। प्रथमो विवेदनैरागव्योतिरपभर्तबाहु। यत्रा नः पूर्वे पितरः परेयुरेणानिज्ञानानुस्वाह। मातरीकव्यैर्यमो अङ्गीरोभिर्बृहस्पतिर्ऋत्वाभिर्वावृधानः। देवा पृथिव्ये च देवान् स्वाहान्ये स्वधयान्ये वदन्ति। इमं यमप्रस्तरमायिषीयाङ्गीरोभिः पितृभिः संविधानः। त्वामन्त्राः कविधस्तावाहन्वेराजन् हविषामादयस्व। अङ्गीरोभिरागहि यज्ञेभिर्यमावैरूपैरिहमादयस्व। विवस्वन्तं हुवेयः पिता तेऽस्मिन् यज्ञे बर्हिष्यामि सत्य। अङ्गीरसो नः पितरो नवद्वाथर्वाणो भृगवः सोम्यासाः। तेषां वयं सोमतो यज्ञियानामपि भद्रेदौ मनसे स्याम। ते पथिभिः पूर्वेभिर्यत्रा नः पूर्वे पितरः परेयुः। स्वधया मदन्तायमं पश्यासि वरुणं च देवम्। सङ्गच्छस्व पितृभिः संयमेनेष्टापूर्तेन परमे व्योमन्। हित्वायावद्यं पुनरस्तवेहि सङ्गच्छस्व तन्वा सुवर्चाः। अवेदवीतवि च सर्पदातोऽस्मायेतं पितरो लोकमक्रन्। अहोभिरद्भिरक्तभिर्व्यक्तं यमोददात्यवसानमस्मै। अतिद्रवसारमेयौ श्वानौ चतुरक्षौ सबलौ साधुना पथा। अथा पितॄन् ये सधमादं वदन्ति तौ ते श्वानौ यमरक्षितारौ चतुरक्षौ पथिरक्षी विचक्षसौ। ताभ्यामेनं परिदेहि राजन् स्वस्तिदास्मानमेवं च देहि। सावसुकृपावुदं बलौ यमस्य दूतौ च रतो जनान् तावस्मभ्यं दृशये सूर्याय पुनर्दाता वसुमध्येह भद्रम्। यमाय सोमं सुनदयमाय जुहुता हविः। यमं यज्ञो गच्छत्यग्निदूतो अरं कृतः। यमाय घृतवद्धविर्जुहोदप्रच तिष्ठत। स नो देवेष्वायमद्दीर्घमाय प्रजीवसे। यमाय मधुमत्तमं राज्ञे हव्यं जुहोतन। इदन्नमऋषिभ्यः पूर्वजेभ्यः पूर्वेभ्यः पथिकृद्भ्यः त्रिकदृगेभ्यः पददिशुर्वीरेकमिद्बृहत्। विष्णुगायत्री छन्दांसि सर्वाताय माहीता। वीरतामवरमुत्परा समुन्मध्यमाः पितरः सोम्यासाः। अरुण्यैरृकाऋतज्ञास्ते नो पितरो हवेषु। इदं पितृभ्यो नमो अस्मद्यये पूर्वासोऽयमुपरासयीयुः। ये वार्थिवेन जस्यानिषत्ता ये वा नूनं सुवृजनासु भिक्षु। आहं सुविदत्ताङ्गविच्छिनपादं च विक्रमाणं च विष्णोः। ये स्वधया सुतस्य भजन्त मित्रस्त इहागमिष्टाः। भूत्यार्वाणिमावो भव्या च कृमाजुषध्वम्। तागतावसासन्तमेनाधानः संयोररपो दधात। उपहूता पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु। आगमन्तु स इह श्रुवन्त्वधिब्रुवन्तु ते वन्तस्मान्। आचार्यानो दक्षिणतो निरत्येवं यज्ञमिरेणीक विश्वे। आयुन्द्रक्षवितरक्तेन जिह्वायद्भागः पुरुषताकराम। आसीनासो अरुणीनामुपस्थे रयिन्धत्तदासुषे मर्त्याय। भूतेभ्यः पितरस्तस्य वस्वः प्रयच्छतैभोर्जं दधात। येन पूर्वे पितरः सोम्यासो नो हिले सोमपीठं वसिष्ठाः। एभिर्यमस्तं रराणो हवीं शुश्रन्नुसद्भिः प्रतिकाममस्तु। एतादृशुर्देवत्राजेहमानाहोत्राविदस्तोमदष्टारो अर्कैः। आज्ञेयायुर्विदत्तेभिर्वां सत्यैः कर्यैः पितृभिर्घर्मसद्भिः। ये सत्यासो हविरतो हविष्वा इन्द्रेण देवैः सरथं दधानाः। आग्ने याहि सहस्रं देववन्दैः परैः पूर्वैः पितृभिर्घर्मसद्भिः। अग्निष्वात्ताः पितरेह गच्छत सरस्वरस्वरसुप्रणीतयः। अत्ताहवीं भिप्रयसानि बर्हिष्यथारयं सर्ववीरं दधातन। त्वमग्नयीरितो जातवेदो वाढव्यानि सुरभीणि पृथ्वी। पितृभ्यः स्वतया ते अक्षन्नद्धि त्वं देव प्रियता हवींषि। ये देव ये जनेयां च विद्मयां पूजनप्रविद्मा। त्वं वेद्धयति ये जातवेदः स्वधाभिर्यज्ञं सुकृतं जुषस्व। ये अग्निदग्धा ये अनग्निदग्धा मध्ये दिवस्वधया मादयन्ते। तेभिः स्वरालसूनीतिमेतां यथा वसन्तन्नं कल्पयस्व। मैनामग्ने विदहो माभिशोचो वास्यत्रजं दिक्षिपो वा शरीरम्। यदा श्रुतं प्रणवो जातवेदोऽथे मेनं प्रहीनुतादृभ्यः। श्रुतं यदा करसि जातवेदोऽथे मेनं परिदत्तादृभ्यः। यदा गच्छात्यसूनीतिमेतामथा देवानां वशनीर्भवाति। सूर्यं चक्षुर्गच्छतु वातमात्माद्यां च गच्छ पृथिवीं च धर्मणा। अवो वा गच्छ यदि तत्र देहि नमोषधीषु प्रतिष्ठा शरीरैः। अजो भागस्तपसातं तपस्वतं ते शोचिस्तपदं ते अर्चिः। यास्ते शिवास्तन्वो जातवेदस्ताभिर्महैनं सुकृतामलोकम्। अवासिपुनरग्ने पितृभ्यो यस्त आहूतश्चलति स्वधाभिः। आयुर्वसानमुपवेदसेनः सङ्गच्छतां तन्वा जातवेदः। यत्ते कृष्णस्य गुणादुतोदविलीनः सर्पमुदवा स्वावरः। अग्निष्टद्विश्वादगतं कृणोतु सोमस्य यो ब्राह्मणान् आविवेश। अग्नेर्वर्मपरिगोभिर्जयस्व सम्प्रोन्नुष्वपीवसामेददात। नेत्वा धृष्णुर्हरसादर्वेषाणो दधिग्विधक्षन् पर्यङ्कयाते। इमग्नेतवसम्माविहित्वरः प्रियो देवानामुत सोम्यानाम्। एषयश्च वसो देवपानस्तस्मिन् देवामृता मादयन्ते। द्रव्यारमग्निं रहीणोमि दूरं यमराज्ञो गच्छतु प्रवाहः। इहैवायमितरो जातवेदा देवेभ्यो हव्यं वहतु प्रजानन्। यो अग्निक्रव्यात्तविवेशवो गृहमिमं पश्यन्नितरं जातवेदसम्। अङ्गाराणि पितृयज्ञाय देवं सघर्ममिन्वात्परमेशस्ते। यो अग्निक्रव्यवाहनः पितॄन्यक्षावृधाः। वेदो हव्यानि वोचति देवेभ्यश्च पितृभ्यः। सन्तस्त्वा धीमहि सन्तः समीधीमहि। उशन्नु शतावह कृतेर्हविषे अत्तवे। यन्त्वमग्ने समदहस्तमुनिर्वापया पुनः। यां वज्ररोहसुभागदूर्वाभ्यर्कसा। शीतिके शीतिकावति ह्लादिके ह्लादिकावति। मण्डूक्या आसुरङ्गमजिमं स्वा अग्निं हर्षय। पुष्टादुहित्रे वाहनं कृणोतीदं विश्वं भुवनं समेति। यमस्य माता भर्यमाणा महोराजाभिवस्वतो ननाथ। अपागोहन्नमृतां मर्त्येभ्यः पृथ्वी समन्नामदधुर्विवस्वते। उदाश्विनामभरद्यत्तदासीरजादिद्वामिथुनाशरण्योः। प्रविद्वाननष्टपशुर्भुवनस्य गोपाः। सत्त्वैतेभ्यः परिददत्पितृभ्योऽग्निर्देवेभ्यः सुविदत्तेभ्यः। आयुर्विश्वायुः परिपालयित्वा पूषा पादप्रपथे पुरस्तात्। यत्रासते सुकृतो यत्र ते यजस्तत्र त्वा देवस्य विचादधातु। पूषेमासा अनुवेद सर्वाः सो अस्मान् अभयसमेन नेषत्। सर्ववीरो प्रयुच्छन् पुरयेतु प्रजानन्। प्रभाते प्रधामजनिष्ठपूषा प्रभाते दिवः प्रभाते पृथिव्याः। उभे अभिप्रियतमे सहस्ते आसपराजरति प्रजानन्। सरस्वतीं देवयन्तो हवन्ते सरस्वतीमध्वरे ताजमाने। सरस्वतीं सुकृतो अर्पयन्त सरस्वती दासुषे वार्यं दात्। सरस्वती रसं जिनातस्वधाभिर्देवि पितृभिर्मदन्ति। आसद्यास्मिन् बर्हिणे मादयस्वानभीवायुषाधेह्यस्मे। सरस्वतीं यां वितरोऽहं ते दक्षिणा यज्ञमभिरक्षमाणाः। सहस्रार्घविलो अत्र भागं रायस्पोषं यजमानेषु देहि। आपो अस्मान् मातरः शुन्धयन्तु घृतेन नो घृतः पुनन्तु। विश्वं प्रवहन्ति देवी रुचिराभ्यस्तुचिराभूतयेमि। रत्सस्तस्कन्दप्रथमाम् अनुद्यो निमञ्चयो निमञ्चश्च पूर्वाः। समानं यो निमनु सञ्चरं तं रत्सं जुहोम्यनु सप्तहोत्राः। यस्ते द्रक्षस्कन्दयस्ते अंसर्बाहुच्युतोधिषणाया उपस्थात्। अध्वर्योर्वायुः फलित्रात्तं ते जुहोमि मनसा वषट्कृतम्। यस्ते दत्तस्कन्नो यस्ते अंसुरवस्तयः परसृजा। अयं देवो बृहस्पतिः सन्तं सिञ्चतुराधसे। पयस्वतीरोषधयः पयस्वन्मामकं वचाः। अपां पयस्वतित्वरस्तेन मा सहसुन्धत। परं मृत्यो अनुपरेहि पन्थां यस्ते स्वैतरो देवयानात्। चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजां वीरिणो मोदवीराय। मृत्योः पदं योपयन्तो यदैतद्राघीयायुक्तधरं दधानाः। आप्यायमानाः प्रजया धनेन शुद्धाः पूता भवत यज्ञियासः। इमे जीवा विमृतैराववृत्रन्नभूद्भद्रा देवहूतिर्नो अद्य। काञ्चो अगामनृतये हसाय ग्राहीयायुप्रतरं दधानाः। इमं जीवेभ्यः परिधिं ददामि वैरान्नुगादपरो अर्थमेतम्। शतं जीवन्तु शरदः पुरुषीरन्तर्मृत्युं दधतां पर्वतेन। यथाञ्जनपूर्वं भवन्ति यथा ऋतव ऋतभिर्यन्ति साधु। तथा न पूर्वमपरोजात्येवाधातरायूंषि कल्पयैषाम्। आरोहतायुर्जगतं गृणानानुपूर्वं यतमानाय तिष्ठा। बृहत्पष्टा सुजनीवासजोषा दीर्घमायुः करति जीवसेवः। इमानारीरविधवा सुपत्नीराञ्जनेन सर्पिषा संवीसन्तु। अनस्रवोऽनैवासुरत्नारोहन्तु जनयो योनिमग्रे। उदीष्वनार्यभिजीवलोकं कदासु मेतमुपशेषयेहि। हस्तग्राभस्य दिशोस्तमेदं वज्रजनित्वमभिसम्बभूथ। धनुर्हस्तादादधारो मृतस्यास्मे क्षत्राय वर्चसे बलाय। अत्रैव त्वमिह वयं सुवीरा विश्वास्पृधो अभिमातीर्देव। उपदर्पमातरं भूमिमेतामुरुव्यचसं पृथिवीं सुदेवाम्। पूर्णं प्रदायुपतिर्दक्षिणामदेरात्वा पादनिर्वृतेरुपस्थात्। उच्छन्दस्वपृथिविमानि वादधासुपायनास्मै भवतु पवञ्चना। माता पुत्रं यथासिताभ्येनं भूमौर्मिः। उच्छन्दमाना पृथिवी सुतिष्ठतु सहस्रं मित उपहिस्रयन्ताम्। ते गृहासो घृतस्तुतो भवन्तु विश्वाहास्मै शरणाः सन्त्वत्र। उत्ते स्तभ्नामि पृथिवीं त्वत्परीमं लोकं निदधन्मो अहं ईशम्। एतां सूनां पितरो धारयन्तु ते प्रायमः साधना देविनोतु। प्रतीचीनेमामहनीष्वापन्नविवादधुः। प्रतीचीन्द्रभावाचमस्त्वं रसनया यथा। भद्रं नो अभिवासयमनाः। हरिः ओम्। तद्ब्रह्मानुगातास्मान् श्रीशक्तरेवतीः। अग्नेरो मा पुनर्वसु अस्मे धारयतं रयम्। पुनरेना निवर्तय पुनरेनान्याकुरु इन्द्रयेना नियच्छत्वग्निरेनामुपाजतु पुनरेता निवर्तन्तामस्मिन् पुष्यन्तु गोपतौ इहैवाग्ने निधारयेह तिष्ठतु चारयिः यन्नियानन्ययनं संज्ञानं यत्परायणम् आवर्तनं विवर्तनं यो गोपाविदं भूवे यबुदानड्ययनं यबुदानट्परायणम् आवर्तनं विवर्तनमपि गोपानिवर्तताम् आनिवर्तनिवर्तय पुनर्न इन्द्रगाधेहि जीवाभिर्भुनजामहै परिवो विश्वतो दधूर्जाघृतेन पयसा ये देवाः के च यज्ञियास्ते रय्यां क्रीडन्तु नः आनिवर्तनवर्तय निनिवर्तनवर्तय भूम्याश्चतस्रः प्रतिशस्ताभ्ययेनानिवर्तय भद्रं नो अभिवादय मनाः अग्निवीरे भुजाञ्जविष्ठं सारामित्रं उद्धरीतुम् तस्य धर्मं स्वारेणीः सपर्यन्ति मातुरुधाः मातार्पणीलं भासाकेतुं वर्धयन्ति राजते श्रेणीदन् हर्यो विशां गातुरे विप्रयदानद्दिवो अन्तान् कविरभ्रं दीध्यानः द्रव्यामानुषस्योर्ध्वस्तस्थावृद्ध्वा यज्ञे निम्नं सद्मपुरयेति क्षेमो हरिर्यज्ञसृष्टितस्य गातुरेति अग्निं देवावासीमन्तम् जिज्ञासाहं दुवयिषेऽग्निं पूर्वस्य सेवस्य अग्रे सूनुमायुमाहुः नरो ये के चास्मदा विश्वे ते वामास्युः अग्निं हविषावर्धन्तः कृष्णस्वेतो ऋषो यामो अस्य भ्रद्ररिद्रभुतसो नो यशस्वान् हिरण्यरूपं जनीराजयान एवा ते अग्ने विमतो मनीषामूर्जो नपादमृतेभिः सयोषाः गिरावक्षस्सुमदीयानैषमूर्जं सुक्षितिं विश्वमाभाः आग्निन्नस्ववृत्तिभिर्होतारं त्वा वृणीमहे यज्ञायस्तेन्न बर्हिषे विगोमदे क्षीरं वावतसोजिषं विवक्षसे स्वाभुवः शुम्भन्त्यश्वराधसः ते त्वामुपसेतनी विगोमदरिजीतिरग्नाहुतिर्विवक्षसे ते धर्मान आसते जुगुभिः सिञ्चतीरिव कृष्णारूपाण्यर्जुना विभोमदे विश्वाधिश्रियोधिषे विवक्षसे यमग्ने मन्यसे रयिं सहसावन्नमर्त्य तमानो वाजसातये विभोमदे यज्ञेषु चित्रमाभरा विवक्षसे अग्निर्जातो अथर्वणा विदस्विश्वानि काव्याः। भुवद्दूतो विवस्वतो विभो मदे प्रियो यमस्य काम्यो विवक्षसे। त्वां यज्ञेष्वीरतेऽग्ने प्रयत्यध्वरे त्वं वसूनि काम्या विभो मदे विश्वा दधासि दाशुषे विवक्षसे। त्वां यज्ञेष्वृत्विजं चारुमग्ने निषेधिरे घृतप्रतीकं मनुषो विभो मदे शुक्रं चेतिष्ठमक्षभिर्विवक्षसे। अग्ने शुक्रेण शोचिषोरुप्रथयसे बृहत् अभिक्रन्दन् वृषायसे विभो मदे गर्भं दधासि धामिषु विवक्षसे। कुहस्तुत इन्द्रः कस्मिन् नद्यजने मित्रो न श्रूयसे। ऋषीणां वायः क्षये गुहावाचक्रीडे युला इह स्तुत इन्द्रो अस्मे अद्यस्तमे वज्रीषवः मित्रो न योजनेष्वायसश्चक्रे असाम्या महो यस्पतिः समसो असाम्या महो नृम्णस्य दूतिः भर्ता वज्रस्य धृष्णो पिता पुत्रमेव प्रियम् स्वावातस्य धुरी देवो देवस्य वज्रिवः पदाभिरुक्मदानसोष्यध्वरः त्वं ज्ञातिद्वादस्यास्वाहात्मनावहध्यै ययोर्देवो नमर्त्यो यन्तानिर्विदाय्याः अधग्नं दोषावृच्छते वाङ्करक्षारागृहम् आजग्मतः परागाद्दिवश्चग्मश्च मर्त्यम् आनन्द्रवृक्षसे स्वागं ब्रह्मोद्यतम् तत्त्वायाजामहे वस्तुष्टं यद्धन्नमारुषम् कर्मादस्योरभिनो अमन्तुरन्यव्रतो अमारुषः मित्रहन्वधक्तासस्य संभय त्वन्न इन्द्रसूरसूरैरुतत्रोतासो बर्हणा रुद्रा देवि मूर्तयो नमं दक्षोणयो यथा त्वं दारुरहत्ये चोदयोन्रेन्धार्भाणे सूरवज्रिवः गुहायतीकवीनां दिशां नक्षत्रसवसाम् मक्षूदार इन्द्रदाराप्नसवाक्षारे सूरवज्रिवः यद्धसुष्णस्य दम्भयो जातं विश्वं सयावधिः मा बुद्ध्य इन्द्रसूरवस्वीरस्मे भूवन्नभिष्टयः वयं वयं तासां सुम्ने श्यामवज्रिवः अस्मे राध इन्द्र सन्तु सत्याहिं सन्ति उपस्पृशाः विद्यामयासां भुजो धेनूनां नवज्रिवः हस्ताय नवजीवर्धरक्षास्त्रीभिर्वेद्याम् स्वष्टं परिप्रदक्षिणिद्विश्वाय वेदिस्रः विवेदिन्द्रसोदरो मम्मारीरन्नावसवानवसुस्तन् धीनः। यजामह इन्द्रं वज्रदक्षिणं हरीणां रथ्यां विव्रतानाम् भूर्दयमानो विराधसा हरीन्वस्य यामने विदेवस्मिन्द्रो मघैर्मघावृत्ताभूवत् दुर्वाजर्भुक्षाः पत्यते समो वक्ष्णो विलासस्य नामचित् यदा हरीयमस्य वहतोऽपि सूरिभिः आतिष्ठति मघवासनश्रुत इन्द्रो वाजस्य दीर्घस्रवसस्पतिः सोऽचिन्नवृष्टिर्योत्सा इन्द्रश्मश्रूनिहरिताभिप्रष्टुते अवरेति सुक्षयं सुते मधुजिद्धूनादिवादो यथावनम् लोपाचाविवाचो वृद्धवाचः पुरोसहस्रासीवाजघान तत्तदिरस्य पौंस्यं गृणीमसि विदेवयस्तवीषीं वा वृधे समाः सोमं इन्द्रविमदाजीजनन्तपूर्व्यं पुरुतमं सुदानये विद्माह्यस्य भोजनमिनस्य यदा वसन्नगोपाकरामहे मानिर्नयेनासख्याभियोषस्तवजेन्द्रविमदस्य चरिषेः विद्माहि ते प्रमतिं देवता विमदस्ते सन्तु सख्या शिवानि। అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.